श्रीमद्भागवत महापुराणं प्रथमस्कन्दं एकादशोऽध्यायं। सूत उवाच आनर्तान् स उपव्रज्य स्फृद्धान् जनपदान् स्वकान् दध्मौ दरवरं तेषां विषादं शमयन्निव स उच्चकाशे धवलोदरोदरोऽपि उरुक्रमस्याधरशोणशोणिमा दाध्मायमानः करकञ्जसम्पुटे यथाब्जषण्डे कलहंस उत्स्वनः तमुपश्रित्य निनदं जगद्भयभयापहं प्रत्युद्ययुः प्रजा सर्वा भर्तृदर्शनलालसाः तत्रोपनीतबलयो रवेर्दीपमिवादृताः आत्मा रामं पूर्णकामं निजलाभेन नित्यदा प्रीत्युत्फुल्लमुखाः प्रोचुः हर्षगद्गदया गिरा पितरं सर्वसुहृदम् अवितारमिवार्भकाः नतास्मते नाथ सदाङ्घ्रिपङ्कजं विरिञ्च वैरिञ्च सुरेन्द्रवन्दितं परायणं क्षेममिहेच्छतां परं न यत्र कालः प्रभवेत् परः प्रभुः भवायनस्त्वं भव विश्वभावन त्वमेव माताथ सुहृत्पतिः पिता त्वं सद्गुरुर्नः परमं च दैवतं यस्यानुवृत्त्या कृतिनो बभूविम अहो सनाथा भवता स्म यद्वयं त्रैविष्टपानामपि दूरदर्शनं प्रेमस्मितस्निग्धनिरीक्षणाननं पश्येम रूपं तव सर्वसौभगं यर्ह्यम्बुजाक्षापससार भो भवान् कुरून्मधून्वाथ सुहृद्दिदृक्षया तत्राब्दकोटिप्रतिमः क्षणो भवेत् रविं विनाक्ष्णोरिव नस्तवाच्युत इति चोदीरिता वाचः प्रजानां भक्तवत्सलः शृण्वानोऽनुग्रहं दृष्ट्या वितन्वन् प्राविशत्पुरीं मधुभोजदशार्हार्ह कुकुरान्धकवृष्णिभिः आत्मतुल्यबलैर्गुप्तां नागैर्भोगवतीमिव सर्वर्तु सर्वविभव पुण्यवृक्षलताश्रमैः उद्यानोपवनारामैः वृतपद्माकरश्रियं गोपुरद्वारमार्गेषु कृतकौतुकतोरणां चित्रध्वजपताकाग्रैः अन्तःप्रतिहतातपां सम्मार्जितमहामार्ग रथ्यापणकचत्वरां सिक्तां गन्धजलैरुक्तां फलपुष्पाक्षताङ्कुरैः द्वारि द्वारि गृहाणां च दध्यक्षतफलेक्षुभिः अलङ्कृतां पूर्णकुम्भैः बलिभिर्धूपदीपकैः निशम्य प्रेष्ठमायान्तं वसुदेवो महामनाः अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नश्चारुदेष्णश्च साम्बोजाम्बवती सुतः प्रहर्षवेगोच्छ्वसित शयनासनभोजनाः वारणेन्द्रं पुरस्कृत्य ब्राह्मणैः सुमङ्गलैः शङ्खतूर्यनिनादेन ब्रह्मघोषेण चादृताः प्रत्युज्जग्मूरथैर्हृष्टाः प्रणयागतसाध्वसाः वारमुख्याश्च शतशो यानैस्तद्दर्शनोत्सुकाः लसत्कुण्डलनिर्भात कपोलवदनश्रियः नटनर्तकगन्धर्वाः सूतमागधवन्दिनः गायन्ति चोत्तमश्लोक चरितान्यद्भुतानि च भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्युपसङ्गम्य सर्वेषां मानमादधे प्रह्वाभिवादनाश्लेष करस्पर्शस्मिते क्षणैः आश्वास्य चाश्वपाकेभ्यो वरैश्चाभिमतैर्विभुः स्वयं च गुरुभिर्विप्रैः सदारैस्थविरैरपि आशीर्भिर्युज्यमानोऽन्यैः वन्दिभिश्चाविशत्पुरं राजमार्गं गते कृष्णे द्वारकायाः कुलस्त्रियः हर्म्याण्यारुरुहुर्विप्र तदीक्षणमहोत्सवाः नित्यं निरीक्षमाणानां यदपि द्वारकौकसां नैव तृप्यन्ति हीदृशः
श्रियो धामाङ्गमच्युतम् श्रियो निवासो यस्योरः पानपात्रं मुखं दृशां बाहवो लोकपालानां सारङ्गाणां पदाम्बुजं सितातपत्रव्यजनैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पथि पिशङ्गवासा वनमालया बभौ घनो यथार्कोडुपचापवैद्युतैः प्रविष्टस्तु गृहं पित्रोः परिष्वक्तस्वमातृभिः ववन्दे शिरसा सप्त देवकी प्रमुखा मुदा ताः पुत्रमङ्कमारोप्य स्नेहस्नुतपयोधराः हर्षविह्वलितात्मानः शिशिचुर्नेत्रजैर्जलैः अथाविशत्स्वभवनं सर्वकाममनुत्तमं प्रासादायत्र पत्नीनां सहस्राणि च षोडश पत्न्यः पतिं प्रोष्य गृहानुपागतं विलोक्य सञ्जातमनोमहोत्सवाः उत्तस्थुरारात् सहसासनाशयात् साकं व्रतैर्व्रीडितलोचनाननाः तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावाः परिरेभिरे पतिं निरुद्धमप्यास्रवदम्बुनेत्रयोः विलज्जतीनां भृगुवर्यवैक्लवात् यद्यप्यसौ पार्श्वगतो रहोगतः तथापि तस्याङ्घ्रियुगं नवं नवं पदे पदे का विरमेत तत्पदात् चलापि यच्छ्रीर्न जहाति कर्हिचित् एवं नृपाणां क्षितिभारजन्मनाम् अक्षौहिणीभिः परिवृत्ततेजसां विधाय वैरं श्वसनो यथानलं मिथो वधेनोपरतो निरायुधः स एष नरलोकेऽस्मिन् अवतीर्णस्वमायया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यथा उद्दामभावपिशुनामलवल्गुहासव्रीडावलोकनिहतो मदनोऽपि यासां सम्मुह्य चापमजहात् प्रमदोत्तमास्ता यस्येन्द्रियं विमथितुं कुहकैर्न शेकुः तमयं मन्यते लोको ह्यसङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं व्यापृण्वानं यतो बुधः एतदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्थैः यथा बुद्धिस्तदाश्रया तं मे निरेबला मूढाः स्त्रैणं चानुव्रतं रहः अप्रमाणविदो भर्तुः ईश्वरं मतयो यथा। ओं तत्सत् इति श्रीमद्भागवते महापुराणे प्रथमस्कन्धे नैमिषीयोपाख्याने श्रीकृष्णद्वारकाप्रवेशो नाम 11 अध्यायः।